परितो देवी दाम्नः प्रणीतवासा मनुस्वरूपिण्यः कुर्वन्तु रश्मिमाला अकृन्तयः कुशलानि देवता निखिलाः। प्राग्द्वारस्य भवानी धाम्ना पार्श्वाद्वया रचितवासे मातङ्गिकिटिमुख्यौ मणिसदने मनसि भावयामि चिरं योजनयुगलभोगा तद्वत्परिणाहवलयमणिभीतिः चिन्तामणिगृहभूमिः जीयादाम्नायमाय चतुर्द्वारा द्वारे द्वारे धाम्नः पिण्डीभूता नवीनबिम्बाभाः विदधतु विमलां कीर्तिं दिव्या लौहित्यसिन्धवो देव्यः मणिसदनस्यान्तरतो महनीये रत्नवेदिका मध्ये बिन्दुमयचक्रमीढे पीठानामुपरि विरचिता वासं चक्राणां सकलानां प्रथमा मदसीम्नि फलकवास्तव्यः अणिमाधिसिद्धयो माम् अवन्तु देवी प्रभास्वरूपिण्यः अणिमाधिसिद्धिफलकस्योपरि हरिणाङ्ककण्डकृतचूडाः भद्रं पक्ष्मलयन्तु ब्रह्मी मुख्यश्च मातरोऽस्माकं तस्योपरि मणिफलके तारुण्यो तुङ्गपीनकुचभाराः संक्षोभिणी प्रदानाः श्रान्तिं विद्रावयन्तु दशमुद्राः फलकत्रयस्वरूपे पृद्धूले त्रैलोक्यमोहने चक्रे दीप्यन्ति प्रकटाख्याः तस्सां कीर्ति च भगवती त्रिपुरा तदुपरि विमले धिष्ण्ये तरलदृशस्तरुणकोकनदभासः कामाकर्षिण्याद्याः कलये देवी कलाधरसिखण्डाः।